अस्तन्ति वसे वयम् पठितवन्तः तथा महोदय उन्नतः वामनः उन्नतः वामनः उन्नतः वामनम् इति त्रिषु लिङ्गेषु अद्य वयं पठिष्यामः स्थूलः कृशः स्थूल इत्युक्ते कः भवति यथा स्थूलः युवकः स्थूलः युवकः स्थूलः धावकः स्थूलः क्रीडकः स्थूलः वृद्धः अपि भवितुमर्हति स्थूलः नायकः स्थूलः गायकः स्थूलः रामः स्थूलः गोविन्दः स्थूलः यः कोऽपि भवेत् समीचीनं स्थूलः यः भवति पुनः त्रिषः त्रिषः भवति कमजोरि त्रिषः क तस्य अधे रिकार पुनः स तालव्यषः त्रिषः समीचीनं त्रिषः यथा कृशः आर्यः तथा कृशः बालकः कृशः युवकः कृशः नायकः गायकः यः कोऽपि कृशः भवति पुल्लिङ्गे यः स्थूलः पुनः कृशः दशवंशति भवति पुनः स्त्रीलिङ्गे किं भवति स्थूला समीचीनं स्थूला महिला स्थूला नायिका गायिका धाविका स्थूला पुनः वा कृशः तत्र कृशः भविष्यति आकारान्त भविष्यति कृशा बालिका कृशा युवती कृशा नायिका कृशा गायिका स्थूलः कृशः स्थूला कृशः पुनः नपुंसकलिङ्गे स्थूलं यथा पुस्तकं भवति रामायणपुस्तकं बहु मोटि भवति स्थूलं पुस्तकं स्थूलम् अन्यत् किं किं भवति पुस्तकमेव वदन् वदामः अन्यत् स्थूलं काष्ठं काष्ठम् स्थूलं काष्ठं पुनः यदि बडा अस्ति तर्हि दीर्घः अथवा वृद्धः पुनः यदि मोटा वदामः मोटि पुस्तके तर्हि स्थूलं पुस्तकं यदि तदस्ति पतली तदा कृशं कृशं पुस्तकं कृशं काष्ठं स्पष्टम् अवगतं मैदनी वाक्यानि वक्तुं शक्नुवन्ति एकम् एकं पूर्वं पुल्लिङ्गे वदन् स्थूलः कृशः कस्यापि नाम चेत् स्थूलः युवकः स्थूलः नायकः यदि कस्य नाम जानन्ति तस्य नाम प्रयोक्तुं शक्नुवन्ति इत्युक्ते लघु भवति सूक्ष्मजन्तुः इति वदन्ति यत् वयं नेत्राभ्यां द्रष्टुं न शक्नुमः तस्य कृते यन्त्रस्य आवश्यकता भवति तद् भवति सूक्ष्म लेन्स् इत्यादि कृशः मोटा कमजोरः पतला इति भवती वदतु स्थूलगजभूषणं भवति कृशः स्वाति स्वाति कृशः कृशा स्वाति भूषणं कल्पना वदतु बालकं कस्यापि तस्यापि बालकं कर्म भविष्यति तृतीया विभक्ति स्थूलं विशेषणमस्ति तदपि भविष्यति अहं स्थूलं बालकं कस्यापि कार्यः स्थूलः धावकः अग्रिम विशेष यथा वदति तथैव विशेषणं स्थूलं लघुरिष्वली भवितुमर्हति
अभीमः स्थूलः अस्ति अभीमः स्थूलः अस्ति दोषम् आसीत् अथवा शापात् स्थूलस्य पुस्तकस्य पत्रं पठामि स्थूलस्य पुस्तकस्य अहम स्थूल पुस्तक पठा यदि पत्र बोली चाहिए तरी अहम स्थूल से पुस्तक से पत्र पठा हाँ स्थूल भाव भाव कष्ट अग्रे चला क्षमा नर क्षमा कर्म न शक्नोदृश ऐसा ईदृश पत्र ईदृश पत्र आर्य पार्श्वे नास्तिदृश पत्र क्षमता ईदृश नीदृश आसंद आसंद अस्त ईदृश आसंद मम गृह नास्तिदृश समीचीन ईदृश आसंद मम कार्यालये नास्ति समीचीन पुनः स्यूतः ईदृशस्य कृते समीपं भवति न ईदृशः ईदृशः स्यूतः मम मित्रस्य अपि अस्ति ईदृशः स्यूतः मम मित्रस्य अपि अस्ति पुल्लिङ्गे ईदृशः ऐसा ईदृशः स्यूतः ईदृशः आसन्दः ईदृशः दण्डदीपः ईदृशः दण्डदीपः मम प्रकोष्ठे नास्ति लघु अधो वक्रदीपः वक्रदीपे इत्युक्ते भूयता भवति वक्रदीपः ईदृशः पुनः एतत् किं शेतफलकमेव ईदृशः श्वेतफलकम् ईदृशं भवति ईदृशः सुधाखण्डः मम विभागे अस्ति वक्तुं शक्नुवन्ति ईदृशः बालकः मम विद्यालये अपि अस्ति ईदृशः शिक्षकः मम विद्यालये अपि पाठयति ईदृशः पुनः विद्यालयः रुडकी मध्ये एकः इतोपि अस्ति ऐसा विद्यालयः वक्तुं शक्नोमि कल्पना ददतु एकवारं सम्पूर्णं करोमि स्त्रीलिङ्गे अपि वदामि नपुंसकलिङ्गे समीचीनम् पुनः ईदृश ईदृशी स्त्रीलिङ्गे भविष्यति ईदृशी ईदृशी उत्पीठिका उत्पीठिका अस्ति ईदृशी उत्पीठिका मम विद्यालये नास्ति दीर्घा अस्ति ईदृशी उत्पीठिका मम गृहे नास्ति ईदृशी लेखनी तथा लेखनी अस्ति ईदृशी अङ्गनी ईदृशी अङ्गनी मम नास्ति समीचीनम् ईदृशी चलवाणी ईदृशी यथा किम् अङ्कनी टिप्पणीपुस्तिका घटी समीचीनम् ईदृशी ईदृशी जवनिका मार्जनी चलवाणी दूरवाणी समीचीनं पुनः ईदृशं नपुंसकलिङ्गे ईदृशम् ईदृशं भवनं चिन्तयन्तु ईदृशं भवनं यदि मन्दिरमस्ति ईदृशं मन्दिरं यदि गृहमस्ति ईदृशं गृहं पुष्पमात्र अस्ति ईदृशं पुष्पं समीचीनं पुष्पस्य कृते ईदृशं पुष्पम् ईदृशं नेत्रम् ईदृशं व्यजनं वातायनं द्वारं समीचीनम् इदानीं वाक्यानि वदन्तु त्रिशुलिङ्गे वीरभरतः विश्वविद्यालयः मम राज्ये नास्ति ईदृशः विश्वविद्यालयः मम राज्ये नास्ति ईदृश आसन्द
ईदृशा आसन्दा मम गृहे न सन्ति। आर्य जैसा वैसा यथा मतलब जैसा
जैसे ये था यादृशम भी हो सकता है, यादृश यादृशि यादृशम से मिनु अर्थ होती कि जैसा यादृश जैसा यादृश यादृशी मतलब जैसी यादृशम जैसा अपन चलेंगे यथा अहम करोमि तथा भवान न करोति, जैसे मैं करता हूँ आप नहीं करते, लेकिन यथा यादृश अथवा ईदृश तादृश ऐसा जैसे भाई मेरे पास है वैसे आपके पास नहीं है ठीक है ना। और क्यों सकते वाक्य नहीं बता किसी का विभक्ति आधार में भगवान की दृश्य नगरे निवसती
रवि सप्तमी हो गई पठितुं
पुनः वाक्यानि वक्तुं शक्नोमि जाति भवति उत्तरम् अर्थ आवश्यकता पठनार्थम अथवा पठितुं समान अहं पठनार्थं विद्यालयं गच्छामि अथवा अहं पठितुं विद्यालयं गच्छामि भवति वदतु श्रोतुम् अहं सम्भाषणं श्रोतुं मम पार्श्वे क्रीडाप्राङ्गणं गच्छामि अहं गच्छामि समीचीनं रक्तं दानं कर्तुं दातुं अहं रक्तं दातुं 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 दा धातुः अस्ति ददाति भवतस्य ददातु ददाति रक्तस्य दानं अतः अहं रक्तदानं कर्तुं रक्तदानं कर्तुं गच्छामि अथवा रक्तं दातुं गच्छामि समीचीनम् अग्रे पुनः किमस्ति किन्तु यथा अहम् आङ्ग्लं किञ्चित् किञ्चित् जानामि किन्तु न वदामि पिपासा अस्ति किन्तु अहं न पिबामि लेखनी अस्ति किन्तु अहं न लिखामि समीचीनम् पुनः किं पत्रम् अस्ति किन्तु अहं न पठामि पुस्तकम् अस्ति किन्तु अहं न आनीतवान् अथवा न उद्घाटितवान् इतोपि वक्तुं शक्नोति श्वेतफलकम् अस्ति किन्तु इदानीं न चलति वातायनं वातायनम् उद्घटितम् अस्ति किन्तु वायुः न आगच्छति उक्तं खलु डिग्रि उपाधि अहं वाक्यं वक्तुम् इच्छामि किन्तु वक्तुं न शक्नोमि अहम् आङ्ग्लभाषां पठामि विद्यालये किन्तु संस्कृतम् अपि पठामि यतोहि संस्कृतं मम विषयः नास्ति भक्तिभाषणमासीत् संस्कृतम् इदानीं संस्कृतं मम विषयः नास्ति किन्तु अहं पठामि समीचीनं हा कल्पनं त्वं न खादसि यदि त्वं दृश्यते तर्हि खादसि भवान् न खादति हा भवति विद्युत् अस्ति किन्तु अहं दण्डदीपं न ज्वालयामि समयमस्ति किन्तु अहं न पठामि समयः अस्ति किन्तु अहं न पठामि गोसोमं पुनः निश्चयेन अहं निश्चयेन अभियन्ता भविष्यामि अहं निश्चयेन उत्तमः चिकित्सकः भविष्यामि अहं निश्चयेन उत्तमः शिक्षकः भविष्यामि
हम निश्चयेन उत्तमः किं भवितुम् इच्छति वा डॉक्टर इंजीनियर डॉक्टर इंजीनियर अहम् निश्चयेन निश्चयेन कन्फर्म अहम् निश्चयेन उत्तमः चिकित्सकः भविष्यामि समीचीनम् अहम् निश्चयेन उत्तमा नायिका भविष्यामि गायिका भविष्यामि राजकीय प्रायश
प्राइस अन लिखो सायंकाले आपणे सम्मर्दः भवति सम्मर्दः इत्युक्ते किं प्रायः सायंकाले आपणे सम्मर्दः भवति प्रायशः मम विद्यालये प्रतिदिनं कक्षा चलति प्रायशः अहं विद्यालयं गच्छामि प्रायशः अहं रात्रिकाले चलचित्रं पश्यामि गर्जन अहम न श्रृणोमी अथवा न श्रुतवती कदापि
भवति किं न पद्यते व्याघ्रं न पश्यामि इति अहं पुंसः न पश्यामि उष्ट्रं न पश्यामि इदानीं पर्यन्तम् अहम् उष्ट्रम् इदानीं पर्यन्तं न दृष्टवान् मार्जारः मूषकं खादति अश्वसिंहेन भयं करोति अभिज्ञेति सर्पः भवति सर्पः दृश्यन्ते दृश्यन्ते शायसः ग्रामे नगरे क्षेत्रे सर्पाः दृश्यन्ते दिखायते दृश्यते एकवचने बहुवचने दृश्यन्ते दृश्यन्ते इदानीं पक्षिणां नामानि समीचीनम् उपरि लिखितमस्ति पक्षिणः अथवा बहुसारे पक्षी उष्ट्रपक्षी समीचीनम् उष्ट्रपक्षी भवति हंसः पुनः मयूरः पुनः काकः चातकः चातकः जानन्ति चातकपक्षी रात्रिकाले चलति चन्द्रमा तस्य तद् वियोगः अपि भवति चातकचातकी इति भवति रात्रिकाले तयोः वियोगः भवति चातकचातक्योः पुनः प्रातःकाले मेलनं भवति एवमेव अस्ति पुनः कारण्डवः कारण्डवः अथवा सेनः कुक्कुटः मीनरङ्गः नसुकः उल्लुकः धाम्रा बकः कपूतः जतुकः Gracias.